ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितेषु अपत्याधिकारप्रकरणे भवामः। अपत्याधिकारप्रकरणस्यास्य अस्माकं क्रमे 35 पाठः गतपाठः प्रवृत्तः। तस्मिन् 35 पाठे अस्माभिः यद्यत् पठितं तद् एकवारं स्मरामः। तत्र सर्वादौ अस्माभिः सूत्रं पठितं रेवत्यादिभ्यष्ठक् इति। तत्र रेवत्यादिगणे पठितेभ्यः शब्देभ्यः अपत्यार्थे ठक् इति प्रत्ययः भवति इति अस्माभिः तत्र ज्ञातं। तदनन्तरं तत्र ठ स्थाने इकादेशः यः तत्र सप्तमाध्याये उक्तः सः इकादेशविधिः अपि अस्माभिः पठितः ठस्येकः इति। तत्र च अङ्गात् विहितस्य ठस्य इकादेशः भवति इति पठितं। यत्तु अङ्गात् साक्षात् न विहितः भवति ठ, अठच् इत्यादिषु मध्ये एव विद्यमानः भवति ठ, तस्य तु इकादेशः न भवति इति अपि अस्माभिः कश्चन व्याख्यायाम् उक्तः सिद्धान्तः ज्ञातः। रैवतिकः इत्यादीनि रूपाणि साधितानि। ततः परं सूत्रं पठितं गोत्रस्त्रियाः कुत्सनेन च इति। तत्र गोत्रं या स्त्री तद्वाचकात् शब्दात् णठकौ इत्येतौ प्रत्ययौ भवतः कुत्सायां गम्यमानायाम्। अपि च एतौ प्रत्ययौ युवापत्यार्थे एव भवतः सूत्रारम्भसामर्थ्यात् अथवा णठकोः आरम्भसामर्थ्यात् इति। अतः तत्र एवं रीत्या अस्माभिः सूत्रार्थः पठितः। तत्र गार्ग्याः युवापत्यं जाल्मः गार्गः भवति। गार्ग्याः युवापत्यं जाल्मः गार्गिकः अपि भवति। एवं रीत्या रूपाणि साधितानि। तत्र प्रक्रियाक्रमानुरोधेन उक्तं यत् अत्र भूतपूर्वगतिम् आश्रित्य नाम णप्रत्ययः ढप्रत्ययः यद्यपि एतावता न सम्पन्नः भवति ततः अपि पूर्वमेव भस्याढे तद्धिते इत्यनेन पुंवदभावः भवति। अतः गार्ग्य इति शब्दादेव तत्र अस्माभिः युवापत्यार्थकः णप्रत्ययः युवापत्यार्थकः ठक् च प्रत्ययः क्रियते कुत्सायां गम्यमानायाम् इति एतावान् विशेषः अस्माभिः गते उदाहरणे पठितः। तत्र किमुच्यते चेत् नाम भूतपूर्वगतिम् आश्रित्य यदा वयं गार्ग्य इत्यस्मात् शब्दात् णप्रत्ययम् अथवा ठक् प्रत्ययं कुर्वन्तः स्मः तदा तत्र यलोपः यः वक्तव्यः सः यलोपः आपत्यस्य च तद्धितेनाति इत्यनेन वक्तव्यः। यतः परतः
आत् भिन्नः नाम तादृशः प्रत्ययः वर्तते यस्य आरम्भे आकारः नास्ति। अणप्रत्ययस्य तु आरम्भे अ अस्ति अथवा अ एव तत्र वर्तते। अपि च तत्र एतद् यत् वर्तते अस्माकं ठक् प्रत्ययः यः वर्तते तस्यापि आरम्भे आ नास्ति, तस्यापि आरम्भे इ इत्येव अस्ति। अतः पूर्वं यदुक्तं यस्य इति लोपः तेन तु यस्येति च इत्यनेन अकारस्य लोपः उच्यते। गार्ग्य अ गार्ग्य इक इत्यवस्थायाम् एवं खलु। आपत्यस्य च तद्धितेनाति इत्यनेन तु यकारस्य लोपः उच्यते। अतः गार्गः गार्गिकः इति रूपद्वयं सिद्धं भवति इत्यर्थः। एतावान् विशेषः अस्माभिः गतपाठे पठितः। तत्र गतपाठस्य अन्ते पङ्क्तिः एवमासीत् व्याख्यायाः। भस्याढे इति पुंवत्वे सति ङीपो निवृत्तौ भूतपूर्वगत्या स्त्रीवाचकत्वमादाय गार्ग्यशब्दान्नठकौ इत्यर्थः इति। इत्यतः अग्रे अस्माभिः अद्यतनपाठे पठनीयम् अस्ति। एवञ्च तद्धितप्रकरणस्य अस्य तत्र 38 पाठः भवति आरब्धः। अस्मिन् 38 पाठे तावत् अस्माभिः गोत्रस्त्रियाः कुत्सनेन च इति सूत्रस्थव्याख्यायाः अवशिष्टः विचारः आदौ विचारयिष्यते। ततः परं तत्र मूले अन्येषां सूत्राणां विषये अग्रे पठिष्यते। किमुच्यते? न च इत्यतः आरब्धव्यं वर्तते। न च वृद्धिनिमित्तस्य च तद्धितस्य रक्तविकारे इति पुंवत्वनिषेधः शङ्क्यः इति। नाम एषः पुंवत्वनिषेधः न शङ्क्यः। एवं खलु। तत्सूत्रं वृद्धिनिमित्तस्य च तद्धितस्य रक्तविकारे इति सूत्रं बहुव्रीहिप्रकरणे पुंवद्भावचर्चायाम् अस्माभिः पठितम् अस्ति। अतः अस्य सूत्रस्य चर्चा अस्माकं वर्तते। इति पुंवत्वनिषेधः शङ्क्यः क्व? तत्र गार्गी इत्यत्र भूतपूर्वगत्या स्त्रीवाचकत्वं यदा आदाय ङीपः निवृत्तिः अपि भवति, अपि च पुंवदभावः क्रियते। सः पुंवदभावः अत्र न भवति। कुतः? वृद्धिनिमित्तस्य च तद्धितस्य रक्तविकारे इति सूत्रस्य प्रवृत्त्या। कुतः कथयति? सौत्रस्य एव अयं निषेधः, न तु भस्याढे इति वार्तिकस्य इत्युक्तत्वात्। तत्र भस्याढे तद्धिते इति सूत्रपठनवेलायां तत्रैव वृद्धिनिमित्तस्य च तद्धितस्य रक्तविकारे इत्यपि सूत्रं समीपे एव भवति इति कृत्वा तत्र कश्चन सिद्धान्तः उच्यते। कः? नाम वृद्धिनिमित्तस्य च तद्धितस्य रक्तविकारे इति पुंवद्भावस्य यः निषेधः, सः निषेधः तु यदि केनचन सूत्रेण पुंवद्भावः कृतः भवति तादृशस्य सूत्रस्य एव निषेधं करोति। यदि तु भस्याढे तद्धिते इत्यनेन वार्तिकेन सह पुंवद्भावः कृतः भवति तर्हि वार्तिकेन कृतस्य पुंवद्भावस्य निषेधस्तु वृद्धिनिमित्तस्य तद्धितस्य च रक्तविकारे इत्यनेन सूत्रेण नैव क्रियते इत्युच्यते। इति पूर्वमुक्तमेव वर्तते। अतः वृद्धिनिमित्तस्य च तद्धितस्य रक्तविकारे इत्यस्य सूत्रस्य तत्र पुंवद्भावनिषेधः अस्माभिः न चिन्तनीयः। पुंवद्भावः अत्र भवत्येव इत्यर्थः
सम्यक्। एवं तर्हि एतावान् विषयः उक्तः। अग्रे कथयति भस्याढे इत्यस्य अर्थात् भस्याढे तद्धिते इत्यस्य तद्धिते विवक्षिते प्रवृत्तिम् अभ्युपगम्य। एवं खलु तद्धिते विवक्षिते, यद्यपि तद्धितप्रत्ययः पूर्वं न जातः भवति, तद्धिते विवक्षिते प्रवृत्तिम् अभ्युपगम्य गार्ग्यशब्दादित्युक्तम्। एवं खलु, यतः अणप्रत्ययः ठक्प्रत्ययः एतावता न जातः भवति यावता अस्य पुंवद्भावः भवति। अतः तत्र एवम् उच्यते तद्धिते प्रत्यये विवक्षिते, न तु तद्धिते प्रत्यये परतः इति। सम्यक्, एषः विषयः बुद्धौ स्थापनीयः। भस्याढे इत्यस्य तद्धिते विवक्षिते प्रवृत्तिम् अभ्युपगम्य गार्ग्यशब्दादित्युक्तं मूले। अग्रे कथयति तच्च समूहाधिकारे भिक्षादिभ्योऽण् इत्यत्र स्फुटी भविष्यति। समूहाधिकारे भिक्षादिभ्योऽण् इति सूत्रपठनवेलायां विषयः इतोपि स्फुटतां गमिष्यति यत् तद्धिते प्रत्यये विवक्षिते अपि तत्र पुंवद्भावादयः व्यवस्थाः प्रवर्तन्ते इत्यर्थः। समीचीनम् इति कश्चन विशेषः अत्र उक्तः। अग्रे पृच्छति स्त्रियाः किम् इति। नाम औपगवस्य अपत्यं युवा औपगविः। नाम तत्र स्त्रियाः इति गोत्रस्त्रियाः इत्युक्तं खलु। किमर्थं तथा उच्यते? गोत्रस्य कुत्सनेन च इत्येव कुतः नोच्यते? तस्य प्रयोजनं कथयति। नाम स्त्रीलिङ्गस्य एव उक्तं। कथयति औपगवस्य अपत्यं युवा औपगविः इति। एवं खलु। नाम औपगवः कश्चन पुमान् अस्ति, पुल्लिङ्गे वर्तते, तस्य अपत्यम् औपगविः एव भवति। यदि स्त्रियाः इति ग्रहणं न क्रियेत तर्हि औपगव इति पुंलिङ्गे विद्यमानात् शब्दादपि णप्रत्ययः ठक् च प्रत्ययः भवति स्म। तेन णप्रत्यये पक्षे औपगवस्य युवापत्यम् औपगवः इत्येव भवति स्म। अपेक्षितः तु कः? औपगविः इति। कः? जाल्मः। एवम् औपगवस्य युवापत्यं जाल्मः पक्षे ठकः पक्षे औपगविकः इति भवति स्म। अनिष्टप्रयोगः जाल्मः, परन्तु सः प्रयोगः न। तत्र जाल्मो वा अजाल्मो वा सर्वविधे अपि अर्थे औपगविः इत्येव प्रयोगः अपेक्षितः। अतः पुल्लिङ्गे कुत्सायां गम्यमानायाम् अयं युवापत्यार्थः णः अपि च ठक् न प्रवर्तेत। तदर्थं तत्र गोत्रस्त्रियाः इत्यत्र स्त्रियाः इति पठितम्। समीचीनम्। ततः अग्रे कथयति प्रकरणादिगम्या कुत्सा इति। नाम प्रकरणादिना प्रकरणेन वा प्रसङ्गेन वा तत्र कुत्सा अत्र अवगन्तव्या, क्व औपगविः। नाम कथं तर्हि एवं कश्चन पृच्छेत, कथं तर्हि औपगविः इत्यनेन कुत्सार्थः कथम् अवगम्येत इति चेत् प्रकरणानुसारम् अथवा सन्दर्भानुसारम्। एषः यदि जाल्मः नास्ति, उत्तमः वर्तते, निन्दायाः तत्र पात्रं नास्ति, तर्हि अयम् औपगविः उत्तमः इत्यर्थः। सः औपगविः एव। यदि एषः जाल्मः वर्तते तर्हि अपि सः औपगविः एव। नाम लोके सन्दर्भं दृष्ट्वा तस्य औपगविः इति व्यवहारः कार्यः इत्यर्थः। अग्रे कथयति प्रत्युदाहरणान्तरं चर्चयति गोत्रेति किम् इति। गोत्रेति कुतः उच्यते?
तत्र उक्तं कारिकेयः इति। नाम गोत्रं या स्त्री ततः एव भवति, न अन्यस्मात् इति। एवं खलु? अतः तत्र कारिकेयः नाम अत्र कारिकेयः इत्यत्र कारिकायाः अपत्यं नाम सामान्यतया अपत्यं तत्र विवक्षितं, न तु गोत्रापत्यम् अपेक्षितं। कारिका काचित् वर्तते, तस्याः अपत्यमेव विवक्षितं, न तु गोत्रापत्यम् अपेक्षितम्। एवं खलु? तर्हि कारिका या वर्तते तस्याः अपत्यं तत्र कारिकेयः एव भवति, नाम युवापत्यमपि कारिकेयः एव भवति। एवं किल? कारिकायाः अपत्यं पुमान् कारिकेयः। यदि तत्र गोत्रमिति नास्ति तर्हि गोत्रभिन्नादपि अयम् अणप्रत्ययः अयं च ठक् प्रत्ययः भवति स्म। यस्य गोत्रसंज्ञा नास्ति तस्मादपि अयम् अणप्रत्ययः ठक् प्रत्ययः च भवति स्म इति चेत् कारिकाशब्दादपि णप्रत्ययः ठक् प्रत्ययश्च भवति स्म। एवञ्च कारिकः एकपक्षे, कारकिकः इति अनिष्टः प्रयोगः भवति स्म, यस्तु नापेक्षितः। अतः तत्र गोत्रग्रहणं सूत्रे कृतम् इति प्रत्युदाहरणस्य अस्य स्वारस्यं वर्तते। समीचीनम्। अग्रे कथयति, अणस्य णित्वं तु अणप्रत्यये णिद्विधानं कृतं खलु, तस्य किं प्रयोजनं? नाम पङ्क्तेः अपि आदौ अहं तत्र इदं वक्तुम् इच्छामि, शृण्वन्तु। अणप्रत्यये अनुबन्धः स्थापितः अण इति, तस्य प्रयोजनं किम्? अ इत्येव स्थापनीयम्। एवं खलु? अतः तत्र कारिका इति शब्दात् अ इत्येव, क्षन्तव्यः, गार्गी इत्यस्मात् अ इत्येव भवतु, तथापि गार्गः इति शब्दः लप्स्यते एव किल। का अपेक्षा तत्र णितः स्थापनस्य? यतः आदिवृद्धिस्तु नापेक्षिता। गार्ग्य अथवा गार्गी शब्दे आदौ एव आदिवर्णः वृद्धिवर्णः एव अस्ति। अतः वृद्धिर्भवतु एतदर्थं तत्र अनुबन्धः स्थापनीयः णप्रत्यये इति नापेक्षितं खलु, अनपेक्षितं खलु, तस्य अपेक्षा एव नास्ति खलु। एवं मानवः। अतः अत्र किमर्थं णित्करणं कर्तव्यम् अण इत्यस्य इति शङ्कायां जातायां तत्र कथयति, भोः णस्य णित्वं तु नाम प्रकृते गोत्रस्त्रियाः कुत्सनेन च इत्यत्र णप्रत्ययस्य णित्वं यद् विहितं वर्तते तत्तु ग्लुचुकायन्याः अपत्यं युवा ग्लौचुकायनः, ग्लुचुकायनी काचिद् वर्तते, तस्याः अपत्यं युवा कः? जाल्मः। सः कः? ग्लौचुकायनः इत्यत्र वृद्ध्यर्थं। तत्र वृद्धिवर्णः नास्ति, तत्र ग्लुचुकायनी इति मूलशब्दः वर्तते। एवं खलु? अतः तत्र आदिवृद्धिः भवतु णितम् आश्रित्य तद्धितेष्वजामादेः इत्यनेन सूत्रेण, अतः तदर्थं णस्य णित्वं विहितं वर्तते। अतः तस्य निष्प्रयोजकता वर्तते इति तु न शङ्कनीयं, केवलम् एकमेव गार्गः इति रूपं दृष्ट्वा। गार्गः इत्यस्य अ इत्यनेनापि सिद्धिः भवितुम् अर्हति स्म, परन्तु ग्लौचुकायनः इत्यादीनां प्रयोगाणां सिद्धिः णितं विहाय न भवितुम् अर्हति। अतः णित्करणं णित्वं णस्य अपेक्षितमेव इत्युच्यते। एवं खलु? एवञ्च एतावान् विशेषः अस्मिन् सूत्रे वर्तते। कस्मिन् सूत्रे?
गोत्रस्त्रियाः कुत्सनेन च इत्यस्मिन्। सम्यक्। इदानीं वयम् अग्रिमं सूत्रं प्रति गच्छामः। वृद्धा ठक् सौवीरेषु बहुलम् इति भवति अग्रिमं सूत्रम्। तत्र वृद्धात् इति पञ्चमी विभक्तेः एकवचनं भवति। ठक् इति प्रथमा विभक्तेः एकवचनं भवति। सौवीरेषु इति सप्तमी विभक्तेः बहुवचनं भवति। बहुलम् इति प्रथमा विभक्तेः एकवचनं भवति। बहुलम् इत्यस्य अर्थं भवन्तः जानन्त्येव। क्वचित् प्रवृत्तिः, क्वचिदप्रवृत्तिः, क्वचिद् विभाषा, क्वचिदन्यदेव। विधेर्विधानं बहुधा समीक्ष्य चतुर्विधं बाहुलकं वदन्ति इत्यादि। भवतु। गोत्रस्त्रियाः कुत्सनेन च इत्यस्मात् सूत्रात् तत्र गोत्र इति अनुवर्तते। कथयति? पूर्वसूत्रा व्याख्यातारं पश्यन्तु। पूर्वसूत्रात् गोत्र इति एकदेशो अनुवर्तते। वृत्तिकारेण तु तत्र कुत्सने इत्यपि अनुवर्तते इत्यपि उक्तं वर्तते। तेन तत्र सूत्रार्थकरणसमये कुत्सने इत्यपि स्वीकृतं वर्तते। अत्रापि स्वीकर्तव्यं। सत्यं सत्यं। यतः सूत्रार्थे पश्यन्तु, तत्र मूले उक्तं ठक् स्यात् कुत्सायाम् इति। अस्तु, अन्यत् किं किम् अनुवर्तते? गोत्रे इति लभ्यते। तस्यापत्यं समर्थानां प्रथमाद्वा तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि अनुवर्तते। तत्र अग्रे कथयति? सौवीरेषु इति प्रकृतिविशेषणम् इति। नाम प्रकृतीनां विशेषणम् एषः वर्तते। कः? सौवीरशब्दः इति। नाम सौवीरगोत्रे वर्तमानात् वृद्धसंज्ञकात् अथवा वृद्धसंज्ञकप्रातिपदिकात् अपत्यार्थे तत्र बहुलं ठक् प्रत्ययः भवति कुत्सायां गम्यमानायाम् इति। तत्र पश्यन्तु, मूले किम् उक्तम्? अस्य अर्थः भविष्यति, स्पष्टी भविष्यति। कस्य? सौवीरेषु इति प्रकृतिविशेषणम् इति। नाम सौवीरप्रकृतिभ्यः इति। तत्र सौवीरगोत्रस्य बोधकानि यानि वृद्धसंज्ञकप्रातिपदिकानि वर्तन्ते। नाम सौवीरगोत्रोद्भवानि वृद्धसंज्ञकानि प्रातिपदिकानि अत्र सौवीरशब्देन विवक्षितानि वर्तन्ते। अत एव तत्र बहुवचनं प्रयुक्तं, सौवीरेषु। अत एव च तत्र सप्तमी विभक्तिः वर्तते। निमित्तसप्तमी तु न एषा। तस्मिन्निति निर्दिष्टे इति सप्तमी न एषा। समीचीनं। तर्हि तत्र उच्यते तदाह वृद्धादिति। नाम मूले सूत्रार्थं कथयति। मूले पूर्वम् एतदपि कथयति। पश्यन्तु, सौवीरदेशोद्भवाः सौवीराः इति। तत्र एतेन सौवीरशब्दस्य अयमर्थः गृहीतः वर्तते। कः? नाम सुवीरदेशोद्भवः, न तु सौवीरदेशः कश्चन देशः। कः? सुवीरदेशः। मया गोत्रविषयः यः उक्तः सः विषयः वृत्तिकारानुरोधेन उक्तः।
काशिकाकारानुरोधेन भवतु। कदाचित् गोत्रविवक्षा अत्रापि अवगता भवति वा इति कौमुदीस्थं समग्रं प्रसङ्गं दृष्ट्वा द्रक्ष्यामः। भवतु। तर्हि किमुच्यते? सुवीरदेशः देशे उद्भवाः, सुवीरदेशोद्भवाः ये सन्ति ते भवन्ति सौवीराः। समीचीनम्। अग्रे उच्यते वृद्धात् सौवीरगोत्रात्। सत्यं। नाम सौवीरस्य गोत्रापत्यानि यानि अथवा सुवीरदेशे ये सन्ति सौवीराः तेषां तेषां गोत्रात् सौवीरगोत्रात् यूनि अर्थात् युवापत्यार्थे। तर्हि अत्र गोत्रशब्देन यतः गोत्रस्त्रियाः इत्यतः गोत्र इति अनुवर्तते खलु। आं सत्यं सत्यं तदेव। प्रकृतेपि तथैव। नाम गोत्रशब्दात् तु एकः एव प्रत्ययः भवति। अतः गोत्रग्रहणसामर्थ्यात् युवापत्यार्थः अत्र लभ्यते। युवा प्रत्ययः अत्र भवति, न तु गोत्रसंज्ञकः प्रत्ययः एको गोत्रे इति नियमात्। नाम गते सूत्रे अस्माभिः यथा विचारितं तद्वदेव अत्रापि विचारः वर्तते प्रत्ययस्य विधानसन्दर्भे। प्रकृतयः भिन्नाः वर्तन्ते, प्रत्ययाः च भिन्नाः स्युः। परन्तु कस्मिन् अर्थे प्रत्ययः विधातव्यः सः अर्थस्तु समानः वर्तते। समीचीनम्। अतः कथयति वृद्धात् सौवीरगोत्रात् यूनि अर्थात् युवापत्यार्थे विवक्षिते। नाम वृद्धसंज्ञकः यः वर्तते तत्र गोत्रार्थः नाम सुवीरस्य गोत्रापत्यः यः तस्मात् युवापत्यार्थे इत्यर्थः। बहुलं ठक् स्यात्। नाम बहुलं ठक् प्रत्ययस्य प्रवृत्तिः भवति। कस्मिन् अर्थे? अर्थः नाम अर्थान्तरमपि अत्र विवक्षितं। नाम अपत्यत्वे युवापत्यत्वे सति तत्र कुत्सा अपि गम्यमाना स्यात् इति भावः। ठक् स्यात् कुत्सायाम् इत्युच्यते। तर्हि तत्र उच्यते प्रत्ययः उदाहरणम् उदाह्रियते। ततः पूर्वं व्याख्यात्रा किमपि उच्यमानम् अस्ति। वृद्धादिति कथयति वृद्धिर्यस्या चामादिस्तद्वृद्धमिति वृद्धसंज्ञकादित्यर्थः। नाम तेन सूत्रेण यस्य वृद्धसंज्ञा विधीयते सः अत्र वृद्धसंज्ञकः अवगम्यते ज्ञातव्यः इत्यर्थः। अग्रे कथयति ठग्रहणं मणस्य अनुवृत्तिनिवृत्त्यर्थं। नाम ठकः ग्रहणमत्र णकारस्य अनुवृत्तेः निवृत्त्यर्थं वर्तते इत्यर्थः सूत्रे। कथयति भागवित्तेरिति मूले पश्यन्तु। भागवित्तेः भागवित्तिकः पक्षे ठक् पक्षे फक् भागवित्तायनः। एवं खलु। भागवित्तेः अर्थात् को अर्थः? भागवित्तेः युवापत्यं नैव भागवित्तिशब्दात् अत्र ठक् प्रत्ययः वक्तव्यः इत्यर्थः इत्येव मूले उक्तस्य अभिप्रायः इति मम भाति किल। किमुक्तं तत्र पश्यन्तु। भागवित्तेः भागवित्तिकः पक्षे फक् भागवित्तिका भागवित्तायनः। नाम भागवित्तेः निन्दितः प्रपौत्रः वंशजः। तर्हि अत्र कथं विग्रहः मूलतः विग्रहः कथं स्थापनीयः? भगवित्तस्य सौवीरं गोत्रापत्यं तदेव मूल व्याख्याता कथयति। भगवित्तस्य सौवीरं गोत्रापत्यं कः भवति? भागवित्तिः। कथं? भगवित्त इत्यस्मात् शब्दात् तत्र गोत्रापत्यार्थे इञ् प्रत्ययः अत इञ् इत्यनेन सम्यक्।
अतः भगवित्त इञ भगवित्त इ आदिवृद्धिः भागवित्त इ यस्य चित्तेन अकारलोपः भागवित् इ भागवित्ति सुप्रत्ययः सस्य ऋत्वविसर्गे सति दाशरथिः दाक्षिः इत्यादीनि यथा सिद्ध्यन्ति तद्वत् भागवित्तिः इति रूपं सिद्ध्यति इत्यर्थः। सम्यक्। अग्रे कथयति तस्यापत्यं युवा इत्यर्थे भागवित्तेः अपत्यं युवा यः वर्तते तस्मिन् अर्थे ठकि इकादेशे कस्मात् भागवित्ति शब्दात् इदानीं ठकि ठक् प्रत्ययः भविष्यति। इकादे न ठक् ठक् ठकि सति इकादेशे सति का स्थितिः भागवित्ति इका खलु इकारलोपः भागवित् इक भागवित्तिका इति रूपम् इत्यर्थः। भागवित्तिकः इति सिद्ध्यति। तर्हि भगवित्तस्य युवापत्यं वस्तुतः एषः कः भागवित्तिकः कुत्सितः युवापत्यं कुत्सितं युवापत्यम् अथवा कुत्सितः प्रपौत्रस्य पुत्रः इत्यर्थः। कुत्सितः प्रपौत्रः इत्यर्थः। सम्यक्। कथयति मूले पक्षे फगिति यतः सूत्रार्थे किमुक्तं वृद्धात् सौवीरात् यूनि बहुलं ठक् स्यात् कुत्सायां पक्षे फक् फगपि भवति इत्यर्थः। केन कथयति ञञोश्च इत्यनेन यतः भागवित्ति शब्दः ञन्तः अतः तस्मात् फकि सति भागवित्ति फ आयनादेशः आदिवृद्ध्यादिकम् इकारलोपे सति भागवित् आयन भागवित्तायन सुप्रत्ययः सस्य ऋत्वविसर्गे सति भागवित्तायनः इति रूपं तत्र भवति सिद्धम्। सम्यक्। अग्रे उच्यते फेष्छ च नैव अस्मिन् सूत्रे एतावानेव विशेषः। आम् पक्षे यत् फक् इति उच्यते तत् प्रायः बहुलग्रहणसामर्थ्यात् एवं खलु यतः तत्र बहुलग्रहणम् इत्यस्य विकल्पः अपि एकः अर्थः अस्ति। अतः विभाषार्थमादाय एव प्रकृते तत्र पक्षे अस्माभिः फक् प्रत्ययः अपि कर्तुं शक्यते बहुलग्रहणसामर्थ्यादेव इति एतावान् विशेषः एतत् सूत्रगतः वर्तते। समीचीनम्। इदानीं वयम् अग्रिमं सूत्रं पठामः। अष्टाध्याय्यामपि तावत् अग्रिमं सूत्रं भवति फेष्छ च इति। सूत्रे पदच्छेदः द्रष्टव्यः। फेः फि इति इकारान्तस्य शब्दस्य पञ्चमी विभक्तेः एकवचनं फेः यथा हरि इत्यस्य हरेः इति भवति। ततः छ इति लुप्तप्रथमान्तनिर्देशः नाम लुप्तप्रथमान्तः प्रत्ययः भवति छः इति। ततः च इति अव्ययपदं भवति। सम्यक्। तर्हि तत्र कस्य कस्य अनुवर्तनं भवति तद् द्रष्टव्यं। वृद्धात् ठक् सौवीरेषु बहुलम् इत्यस्मात् सूत्रात् वृद्धात् इति अनुवर्तते ठक् इति च अनुवर्तते सौवीरेषु इत्यपि वर्तते बहुलम् इति सर्वमपि अनुवर्तते। गोत्रे गोत्रस्त्रियाः कुत्सनेन च इत्यतः गोत्रे इति शब्दः कुत्सने इति च अनुवर्तते। तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सर्वम् अत्र लभ्यते। समीचीनम्। अस्तु किं कथयति व्याख्याता तत् पश्यामः। छेदि लुप्तप्रथमाकं तदस्माभिः उक्तमेव
सूत्रार्थविषये चर्चां न करोति व्याख्याता। मूले उक्तः वा सूत्रार्थः इति द्रष्टव्यम्। आम्, उक्तः। अतः मूलं पश्यन्तु। फियन्तात् सौवीरगोत्रात् अपत्ये छः स्यात्, नाम छ प्रत्ययः भवति। ठक् च पक्षे ठगपि भवति इत्यर्थः। कस्मात्? फियन्तात् इति, यत् फियन्तं वर्तते इति। कदा? कुत्सने गम्ये। कुत्सने गम्ये एतदनन्तरं तत्र मूले पूर्णविरामः स्थापनीयः। मम सविधे या प्रतिः वर्तते, पुस्तकं यद् वर्तते, तत्र कुत्सने एतदनन्तरं पूर्णविरामः अस्ति, गम्ये एतदनन्तरं नास्ति। अतः भवन्तः कुत्सने गम्ये गम्ये एतदनन्तरं तत्र पूर्णविरामं स्थापयन्तु सम्यक्। ततः तत्र अग्रे उच्यते यमुन्दस्येति। मूले पश्यन्तु किमुक्तं? यमुन्दस्य अपत्यं यामुन्दायनिः इति। तत्र यमुन्दो नाम सुवीरदेशे कश्चन, एवं खलु? यथा तत्र सुवीरदेशीयः कश्चन आसीत् भगवित्तः, तद्वत् कश्चन तत्र यमुन्दः अपि भवति। सौवीरदेशश्च कः? एतदर्थम् इतिहासः द्रष्टव्यः। महाभारतादयः ग्रन्थाः अथवा भारतवर्ष का बृहत् इतिहास अथवा भारतकालीन पाणिनीयकालीन भारतवर्ष इत्यपि कश्चन ग्रन्थः महद्भिः आर्यैः तत्र महताश्रमेण साधितः वर्तते। सोऽपि ग्रन्थः तत्र द्रष्टव्यः। समीचीनम्। आम्, तर्हि तत्र उच्यते यमुन्दो नाम सुवीरदेशे कश्चित् इति। सुवीरदेशे कश्चन भवति, तस्य नाम वर्तते यमुन्दः। मूले यमुक्तं पश्यन्तु, यमुन्दस्य अपत्यं यामुन्दायनिः। तत्र कथयति तर्हि तत्र मूले एव कथयति तिकादित्वात् फिङ् नाम तिकादिगणे अयं यमुन्दशब्दः पठितः इति कृत्वा तिकादित्वात् अत्र फिङ् इति प्रत्ययः भवति इत्यर्थः। एवं खलु? तत्र फी सति तिकादिभ्यः फिङ् इत्येव भवति सूत्रम्। अतः तिकादित्वात् फिङ् इत्युक्तं। तिकादिगणः कश्चन वर्तते। ततः यमुन्द फि आदिवृद्धिः, यामुन्द फि फकारस्य आयनादेशः, यामुन्द आयन इ, यामुन्द आयनि, यामुन्द इत्यत्र दकारोत्तरवर्ती यः अकारः तस्य लोपः। यामुन्द आयनि, यामुन्दायनि सुप्रत्ययः सस्यरुत्तविसर्गे सति यामुन्दायनिः इति रूपं सिद्ध्यति। समीचीनम्। तदेव कथयति। तर्हि अग्रे कथयति, मूले पश्यन्तु। तिकादिभ्यः फि इत्युक्त्वा तस्यापत्यं नाम यामुन्दायनेः अपत्यं कः भवति? यामुन्दायनीयः। कस्मिन् पक्षे? छ प्रत्यये पक्षे। फेश्छ च इत्युक्तं खलु। यामुन्दायनिकः इति ठक् पक्षे। तदेव व्याख्याता अपि कथयति पश्यन्तु। यामुन्दायनेः अपत्यं युवा इत्यर्थे कुत्सनाभावात्, कुत्सनायाः भावात् छठगभावे यामुन्दायनिः इति कुत्र उदाहृतं? मूले
मूले कुत्र उदाहरणम् अस्तु अस्तु एतत्तु प्रत्युदाहरणं भवतु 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 अहं भ्रान्तः यामुन्दायनिः इति यामुन्दायनेरपत्यम् इत्यादि किमपि वदति खलु अतः तत् प्रत्युदाहरणस्य चिन्तनं वयम् उदाहरणानि साधयित्वा आगच्छामः क्षन्तव्यः अस्तु पुनः तत्रैव गच्छन्तु मूले एव गच्छन्तु किमुक्तं यमुन्दस्य अपत्यं यामुन्दायनिः तिकादित्वात् फिञ् कुत्र यामुन्दायनिः इत्यत्र इदानीं तस्य अपत्यम् अर्थात् यामुन्दायनेः अपत्यं कः भवति यामुन्दायनीयः कथं फेष्ठछ इत्यनेन सूत्रेण छप् प्रत्ययः एकस्मिन् पक्षे अतः यामुन्दायनि छस्य इयादेशः यामुन्दायनि इय ततः यामुन्दायनि इत्यत्र विद्यमानः यः इकारः तस्य लोपः भवति यामुन्दायन ईय यामुन्दायनीय सुप्रत्ययः सस्य ऋत्वविसर्गे सति यामुन्दायनीयः इति रूपं सिद्धं भवति समीचीनं ततः पक्षे ठगपि प्रत्ययः भवति यामुन्दायनि ठक् इकादेशः आदिवृद्धिः इलोपः यामुन्दायन इक यामुन्दायनिक सुप्रत्ययः सस्य ऋत्वविसर्गे सति यामुन्दायनिकः इति रूपं सिद्धं भवति इत्यर्थः सम्यक् इदानीम् अग्रे प्रत्युदाहरणविचारः व्याख्यातरा क्रियमाणः अस्ति पश्यन्तु मूले किमुक्तं कुत्सने किं यामुन्दायनिः इति एवं खलु तत्र व्याख्यायां कथयति यामुन्दायनेः अपत्यं युवा इत्यर्थे कुत्सनाभावात् नाम यत्र कुत्सनायाः अभावः भवति कुत्सनस्य अभावः भवति अथवा कुत्सनत्वस्य अभावः भवति कुत्सनस्य अभावे छठगाभावे नाम छप्रत्ययोपि न भवति ठक् प्रत्ययोपि न भवति छप्रत्ययः ठक् प्रत्ययश्च क्व भवति कुत्सनायां गम्यमानायामेव तस्यापत्यम् इत्यण् इति नाम यामुन्दायनि इत्यस्मात् शब्दात् कुत्सनायाः अभावार्थे तस्यापत्यम् इत्यनेन अणप्रत्ययः प्राप्तः भवति खलु कस्मिन् युवापत्यार्थे यथा अपत्यार्थे तु पूर्वमेव तत्र तिकादित्वात् फिञ् इति विहित एव अस्ति खलु तस्य अणः कथयति अग्रे मूले पश्यन्तु ण्यक्षत्रिय इति लुक् ण्यक्षत्रिय अर्षयितो यूनि लुगणियोः इति तस्य लुक् एतेन सूत्रेण तस्य लुक् भवति इत्यर्थः सः न तिष्ठति अतः यत्र कुत्सनार्थः न भवति गम्यमानः तत्र यामुन्दायनिः इत्येव प्रयोगः भवति इत्यर्थः इति समीचीनम् अग्रे कथयति तैकायनिरिति मूले पृच्छते सौवीर इति किं तैकायनिः नाम सुवीरदेशोद्भवाः सौवीराः ये सन्ति तत्सौवीरगोत्रवाचकात् शब्दादेव वृद्धसंज्ञकात् तत्र छप्रत्ययः ठक् च विधातव्यः कुत्सायां गम्यमानाय यदि सौवीरस्थः सः नास्ति अपि च कुत्सापि तत्र गम्यमाना वर्तते तर्हि तु छठगौ न अतः कथयति अग्रे पश्यन्तु तैकायनिः इत्युक्तं कथयति व्याख्याता तैकायनेः अपत्यं युवा इत्यर्थे असौवीरत्वात् एवं खलु तैकायनिः सौवीरदेशोद्भवः न सौवीरदेशे भवः न अतः कथयति असौवीरत्वात् छठगभावे नाम छप्रत्ययस्य ठक् प्रत्ययस्य च अभावे तस्यापत्यम् इत्यनेन अणेव भवति इत्यर्थः समीचीनम् अतः तत्र अणिसति तत्र
तस्य अणः अपि लुग् भवति केन अणिक्षत्रिया ऋषयितो योनि लुग्णयोः अतः आहत्य तैकायनिः इत्येव रूपं लभ्यते इत्यर्थः। नाम अकुत्सायां सत्यामपि तैकायनिः इत्येव प्रयोगः भवति इत्यर्थः। समीचीनं भवतु। अग्रे एतावानेव विशेषः अस्मिन् सूत्रे वर्तते। इदानीं वयम् अग्रिमं सूत्रं प्रति गच्छामः। अग्रिमं सूत्रं च इत्थं भवति। फाण्टा हृतिमिमताभ्याम्णभियम् इति पदच्छेदः द्रष्टव्यः। फाण्टा हृतिमिमताभ्याम् इति पञ्चमी विभक्तेः द्विवचनं भवति। णभियम् अत्र प्रथमाविभक्तेः द्विवचनं भवति। समीचीनम्। एवञ्च तत्र विग्रहः द्रष्टव्यः। फाण्टा हृतिश्च मिमतश्च फाण्टा हृतिमिमतौ ताभ्यां फाण्टा हृतिमिमताभ्यां। समीचीनम्। णभियम् णश्च भिञ्च णभियम् इत्यत्र प्रथमाविभक्तेः द्विवचनान्तं भवति। अग्रे उच्यते उभयत्र इतरेतरद्वन्द्वः। प्रकृते उभयत्रापि इतरेतरयोगद्वन्द्वसमासः वर्तते इत्यर्थः। सम्यक्। अनुवृत्तिः केषां केषामत्र भवति चेत् तत्र वृद्धाट्ठक् सौवीरेषु बहुलमित्यस्मात् सौवीरेषु बहुलमित्यनुवर्तते। गोत्रस्त्रियाः णच स्त्रियां कुत्सनेन च गोत्रस्त्रियाः कुत्सनेन च इत्यस्मात् गोत्रे इति तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सर्वमपि अत्र तस्यापत्यं समर्थानां प्रथमाद्वा इति सर्वमपि लभ्यते। भवतु नाम किं कथयति व्याख्याता तद्द्रष्टव्यम्। कथयति शेषपूर्णमिदं नाम तत्र सौवीरेष्विति शेषपूर्णमिदं मूले पश्यन्तु। सौवीरेषु नाम तत्र वृद्धात् सौवीरगोत्रात् इत्यर्थः। सौवीरदेशे उत्पन्नात् कस्माच्चित् तत्र फाण्टा हृति अपि च मिमत इति शब्दाभ्यां द्वाभ्यां णभियौ इति प्रत्ययौ भवतः। तत्र उच्यते व्याख्यात्र उच्यते सौवीरगोत्रादित्यर्थः। नाम सौवीरगोत्रे उत्पन्नात् इति अर्थः अत्र अवगन्तव्यः इत्यर्थः। समीचीनम्। कथयति फाण्टा हृत अस्तु अग्रे उदाहरणचर्चा क्रियते। मूले किमपि कथयति पश्यन्तु। नेह यथासङ्ख्यं याभ्यां प्रत्ययौ विधातव्यौ तौ द्वौ स्तः प्रत्ययौ अपि द्वौ स्तः अतः यथासङ्ख्यमनुदेशः समानाम् इति तिष्ठेत इति नियमः उपतिष्ठेत किल। तथा चेत् फाण्टा हृति शब्दात् णप्रत्ययः मिमत इति शब्दाच्च फिङ् प्रत्ययः स्यात्। परन्तु तथा नास्ति। कथयति नेह यथासङ्ख्यं नाम यथासङ्ख्यत्वमत्र नाश्रयणीयम्। कथयति अल्पाचतरस्य परनिपाताल् लिङ्गात् इति वृत्तिकारः इति। तत्र अल्पाचतरम् इत्यस्य परनिपाताल् लिङ्गात् नाम तत्र अल्पाचतरं यद्भवति तस्य पूर्वनिपातः भवति खलु। अतः तत्र
फाण्टाह् इति शब्दः वर्तते, सः बहुवच् वर्तते। मिमत् इति शब्दस्तु अल्पाच् वर्तते। अतः तत्र वस्तुतः द्वन्द्वे कर्तव्ये। फाण्टाह् इति शब्दस्य परनिपातत्वं स्यात्, अल्पाच् तरस्य मिमत् इति शब्दस्य पूर्वनिपातः स्यात्। अतः वस्तुतः मिमतफाण्टा हृदिभ्याम् इति वक्तव्यम्। तथा अनुक्त्वा फाण्टा हृदिमिमताभ्याम् इति उक्तं। केन? सूत्रकारेण। अतः प्रकृते मिमितफाण्टा हृदिभ्याम् इति यदि उच्यते स्म तर्हि तु कदाचित् यथासङ्ख्यनियमः उपस्थितः भवति स्म। परन्तु तत्र परनिपातव्यवस्थां अत्र भङ्क्त्वा, तस्याः भङ्गं कृत्वा, भग्नं कृत्वा अल्पाच्तरं यद् वर्तते तं तु परतः पठितवान्। कथयति? अल्पाच्तरस्य परनिपाताल्लिङ्गात्। यद्यपि सः पूर्वतः पठनीयः आसीत्, यतः अधिकाच् तु फाण्टाहृति वर्तते। अतः फाण्टाहृति इत्यस्य परतः पाठः कर्तव्यः, मिमत इति शब्दस्य पूर्वं पाठः कर्तव्यः। एवं किल? अतः मिमतफाण्टाहृदिभ्याम् इति वक्तव्ये किमर्थं फाण्टाहृदिमिमताभ्याम् इति उक्तवान्? अतः एतादृशं तत्र अव्यवस्थायाः करणं, पूर्वनिपाते अव्यवस्थायाः तत्र जननम् एव अत्र ज्ञापकं भवति, यत् अत्र यथासङ्ख्यनियमः न प्रवर्तते इति। इति अत्र अस्ति कश्चन विशेषः। अतः तत्र उभाभ्यां शब्दाभ्यां प्रायः क्रमशः प्रत्ययद्वयमपि भवितुमर्हति। फाण्टाहृति इत्यस्मात् णप्रत्ययोपि भविष्यति, फिञ् अपि भविष्यति। मिमतशब्दात् तत्र णप्रत्ययोपि भविष्यति, इञ् प्रत्ययोपि, फिञ् प्रत्ययोपि भविष्यति इति। नाम यथासङ्ख्यनियमः अत्र नास्ति इत्यर्थः। कथयति? भाष्ये तु यथासङ्ख्यम् एव इति स्थितं। भाष्ये तु यथासङ्ख्यत्वमेव अत्र प्रतिपादितं वर्तते। सम्यक्। तर्हि भाष्ये यदि तथा प्रतिपादितं वर्तते तर्हि भवान् एवं कथं प्रतिपादयन् अस्ति इति जिज्ञासा जायते खलु। अतः निश्चयेन अत्र वृत्तिकारः किं कथयन् अस्ति तद् एकवारम् अस्ति द्रष्टव्यम्। वृत्तिकारः कथयति? फाण्टाहृतिमिमितशब्दाभ्यां सौवीर विषयाभ्याम् अपत्ये णफिञौ प्रत्ययौ भवतः फकोपवादः। सः कथयति अग्रे, अल्पाच्तरस्य अपूर्वनिपातः लक्षणव्यभिचारचिह्नं तेन यथासङ्ख्यम् इह न भवति। फाण्टाहृतः फाण्टाहृतायनिः। सम्यक् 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 अवगतम् इदानीं मया। एतत् प्रपञ्चनं सर्वमपि वृत्तिकारस्य अस्ति। अतः दीक्षितस्य अत्र कथनस्य अभिप्रायः कः अस्ति? भाष्ये तु यथासङ्ख्यम् इति स्थितं। नाम तत्र नेह यथासङ्ख्यम् अल्पाच्तरस्य परनिपाताल्लिङ्गात् इति वृत्तिकारः इति यदुक्तं तत्तु वृत्तिकारस्य मतम् उपस्थापितम् एतेन। परन्तु वृत्तिकारेण यथा उदाहरणानि प्रदत्तानि तथैव अत्र उदाहरणानि अनेनापि प्रदत्तान्येव सन्ति। परन्तु भाष्यस्थं प्रसङ्गमानीय वृत्तिकारेण भाष्यविरुद्धं प्रतिपादितमिति ध्वनितं भाष्यस्य उद्धरणं प्रदाय। तथापि यदि भाष्यविरुद्धमेव अपेक्षितं स्यात् तर्हि अयमपि तत्र सर्वाणि उदाहरणानि फाण्टाहृतः फाण्टाहृतायनि मैमतः मैमतायनि इत्यादीनि सर्वाणि अपि उदाहरणानि एषः अत्र न प्रयच्छति स्म इत्यपि कश्चन विचारणीयः अंशः। तथापि भवतु नाम कदाचित् वृत्तिकारेण दीक्षितेन वा उभाभ्यां शब्दाभ्यां
णान्तानि अपि उदाहरणानि फियन्तानि अपि उदाहरणानि दृष्टानि स्युः वाङ्मये शिष्टैः व्यवहृतानि अत एव धैर्येण तथा भाष्ये अनुक्तमपि सिद्धान्तम् अत्र प्रतिपादितवन्तः अथवा कदाचित् भाष्ये एव तत्र स्थलान्तरे एतादृशः प्रयोगः कृतः स्यात् इत्यपि अर्हत्येव भवितुं तत्र नास्ति संशयः। समीचीनं भवतु। एवं तर्हि अत्र अयं कश्चन सूत्रार्थकरणे विशेषः अस्ति। अस्तु, इदानीम् उदाहरणानि अनुसरामः। किं कथयति व्याख्याता? फाण्डाहृतस्य गोत्रापत्यं फाण्डाहृतिः अत इयं कश्चन सौवीरदेशोद्भवः फाण्डाहृतः। समीचीनं। तस्य अपत्यं पुमान् कः भवति? तस्य गोत्रापत्यं पुमान् कः भवति? फाण्डाहृतिः। कथं? फाण्डाहृतिः शब्दसिद्धः अत इय अकारान्तात् अदन्तात् इय प्रत्ययः अत इय इत्यनेन पूर्वं पठितमेव खलु। अतः फाण्डाहृत् इय फाण्डा आदिवृद्धिः पर्जन्यवल्लक्षणप्रवृत्त्या फाण्डाहृत् इ अकारलोपः अर्थात् तकारोत्तरवर्तिनः अकारस्य लोपः फाण्डाहृति इति सिद्ध्यति। समीचीनं। ततः कथयति तस्यापत्यं युवा इति। फाण्डाहृतस्य अपत्यं युवा। तर्हि तत्र फाण्डाहृति इत्यस्मात् शब्दात् कः प्रत्ययः? णप्रत्ययः भविष्यति। यतः णप्रत्ययः फिञ्च प्रत्ययः खलु वेदेन विधीयते, अतः णप्रत्ययपक्षे फाण्डाहृति अ एवं खलु। आदिवृद्धिः इलोपः फाण्डाहृत् अ फाण्डाहृत सुप्रत्ययः सस्य ऋत्वविसर्गे सति फाण्डाहृतः इति रूपं सिद्ध्यति। यत्र तु यस्मिन् पक्षे अणप्रत्ययः न तस्मिन् पक्षे तु तत्र फिञ् इति प्रत्ययः भविष्यति। सम्यक्। अतः तत्र फाण्डाहृति इत्यस्मात् शब्दात् फिञ् प्रत्यये सति तत्र फाण्डाहृतायनिः इति रूपं सिद्धं भवति। कथं? पश्यन्तु। फाण्डाहृति फिञ् आदिवृद्धि पर्जन्यवल्लक्षणप्रवृत्त्या फाण्डाहृति आयन इ आयनि फाण्डाहृति आयनि भत्वात् इकारलोपः फाण्डाहृत् आयनि फाण्डाहृतायनि सुप्रत्ययः सस्य ऋत्वविसर्गे सति फाण्डाहृतायनि इति रूपं सिद्ध्यति। सम्यक्। अग्रे कथयति मिमतस्य अपत्यम् इति विग्रहः मैमत इति पश्चात् मैमतः इति रूपं खलु साधितम्। अतः तत्र कथं विग्रहः? मिमतस्य अपत्यं पुमान्। अतः मिमतशब्दात् णप्रत्ययपक्षे मैमतः इति रूपं कथयति। अग्रे मिमतशब्दे सौवीरगोत्राद् इति न सम्बध्यते। तत्र सौवीरगोत्रात् इति न सम्बध्यते। कस्मिन्? मिमतशब्दे इति। कथयति व्याख्यानात् गोत्रत्वाभावात् च इति भावः। नाम कथं न सम्बध्यते? व्याख्यानात्, तथा प्रयोगः नास्ति इति कृत्वा। अतः गोत्रात् इति न सम्बध्यते। तत्र गोत्रत्वाभावात् नाम तस्य गोत्रत्वं न भवति इति कृत्वा अपि किमर्थं न भवति? तदर्थं तु ऐतिह्यं द्रष्टव्यम्। अतः मिमतस्य अपत्यं मैमतः अथवा मैमतायनिः इति। यतः प्रकृते अपि तत्र प्रकृतिसाक्षात् मिमतशब्दात् अणप्रत्ययपक्षे मैमतः अपि च फिञः पक्षे मैमतायनिः इति रूपं सिद्धं भवति। समीचीनं। तत्रापि फाण्डाहृदिभ्यां फाण्डाहृदिमिमताभ्याम् अणभयम्
इत्यनेन सूत्रेण विहितयोः प्रत्ययोः प्रवृत्तिः अवगन्तव्या इति एतावान् विशेषः फाण्डाहृतिमिताभ्यां णभयोः इति सूत्रस्थः भवति। अत्रैव उपसंहरणम् अस्य पाठस्य क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अस्य अपत्याधिकारप्रकरणस्य 36 पाठः समाप्तिं गतः। नमः सर्वेभ्यः श्रोतृभ्यः।